ॐ नमो भगवते वासुदेवाय। अथाष्टमोऽध्यायः। मैत्रेय उवाच। शनकाद्या नारदश्च ऋभुर्हंसोरुणिर्यतिः नैते गृहान् ब्रह्मसुता ह्यावसन्नूर्ध्वरेतसः। मृषा धर्मस्य भार्यासेद् दम्भं मायां च शत्रुहन्। अशोतमिथुनं तत्तुर्निरतिर्जगृहे प्रजः। तयोः सम्भवल्लोभो निकृतेश्च महामते। ताभ्यां क्रोधश्च हिंसा च यद्दुरुक्तिः स्वशा कलिः। दुरुक्तौ कलिराधत्त भयं मृत्युं च सत्तमं। तयोश्च मिथुनं जज्ञे यातनानिरयस्तथा। संग्रहेण मया ख्यातः प्रतिसर्गस्तवानघ। त्रिः श्रुत्वैतत् पुमान् पुण्यं विधुनोत्यात्मनोमलम्। अथातः कीर्तये वंशं पुण्यकीर्तेः कुरुद्वः। स्वायम्भुवस्यापि मनोर्हरेरंशांशजन्मनः। प्रियव्रतोत्तानपादौ शतरूपापतेः सुतौ। वासुदेवस्य कलया रक्षायां जगतः स्थितौ। जाये उत्तानपादस्य सुनीतिः सुरुचिस्तयोः। सुरुचिः प्रेयसी पत्युर्नेतरायतसुतो ध्रुवः। एकदा सुरुचेः पुत्रमङ्कमारोप्य लालयन्। उत्तमं नारुरुक्षन्तं ध्रुवं राजाभ्यनन्दत। तथा चिकीर्षमाणं तं सपत्न्यास्तनयं ध्रुवम्। सुरुचिः शृण्वतो राज्ञः शीर्ष्यमाहाति गर्विता। न वत्स नृपतेर्धिष्ण्यं भवानारोढुमर्हति। न गृहीतो मया यत्त्वं कुक्षावपि नृपात्मजः। बालोऽसि बत नात्मानमन्यस्त्रीगर्भसम्भृतम्। नूनं वेद भवान् यस्य दुर्लभेऽर्थे मनोरथः। तपसाराध्य पुरुषं तस्यैवानुग्रहेण मे। गर्भे त्वं साधयात्मानं यदीच्छसि नृपासनम्। मैत्रेय उवाच। मातुः सपत्न्याः सदुरुक्तिविद्धः। श्वसन्रुषा दण्डहतो यथा हि हित्वा मिषन्तं पितरं सन्नवाचं। जगाम मातुः प्ररुदन् सकाशम्। तं निःश्वसन्तं स्फुरिताधरोष्ठं। सुनीतिरुतसङ्ग उदोह्य बालं। निशम्य तत्पौरमुखान्नितान्तं। सा विव्यथे यद्गदितं सपत्न्यां। शोतसृज्य धैर्यं विललापशोक। दावाग्निना दावलतेव बाला। वाक्यं सपत्न्याः स्मरति सरोज। श्रिया दृशा बाष्पकलामुवाह। दीर्घं श्वसन्ति वृजिनस्य पार। मपश्यति बालकमाह बाला। मामङ्गलं तात परेषु मस्था। भुक्ते जनो यत परदुःखदस्ततौ। सत्यं सुरुच्या विहितं भवान् मे।
यद्दुर्भगाया उदरे गृहीतः स्तन्येन वृद्धश्च विलज्जते यां भार्येति वा वोढुमिडष्पतिर्माम् आतिष्ठ तत्तात विमत्सरस्त्वं मुक्तं क्षमात्रापि यदव्यलीकम् आराधयाधोक्षजपादपद्मं यदेच्छसे ध्यासनमुत्तमो यथा यस्याङ्घ्रिपद्मं परिचर्य विश्वविभावनायात्तगुणाभिपत्तेः अजोऽध्यतिष्ठत् खलु पारमेष्ठ्यं पदं चितात्मा श्वसनाभिवन्द्यं तथा मनुर्वो भगवान् पितामहो यमेकमत्या पुरुदक्षिणैर्मखैः इष्ट्वाभिपेदे दुर्वापमन्यतो भौमं सुखं दिव्यमथापवर्ग्यम् तमेव वत्साश्रयभृत्यवत्सलं मुमुक्षुभिर्मृग्यपदाब्जपद्धतिम् अनन्यभावे निजधर्मभाविते मनस्यवस्थाप्य भजस्व पूरुषम् नान्यं ततः पद्मपलाशलोचनाद् दुःखच्छिदं ते मृगयामि कञ्चन यो मृग्यते हस्तगृहीतपद्मया श्रियैतरैरङ्गविमृग्यमाणया मैत्रेय उवाच एवं संजल्पितं मातुराकर्ण्यार्थागमं वचः संनियम्यात्मनात्मानं निश्चक्राम पितुः पुरात् नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितं स्पृष्ट्वा मूर्धन्यगगनेन पाणिना प्राह विस्मितः अहो तेजः क्षत्रियाणां मानभङ्गममृष्यताम् बालोऽप्ययं हृदा धत्ते यत् समातुरसद्वचः नारद उवाच नाधुनाप्यवमानं ते सम्मानं वापि पुत्रक लक्षयामः कुमारस्य शक्तस्य क्रीडनादिषु विकल्पे विद्यमानेऽपि न ह्यसन्तोषहेतवः पुंसो मोहमृते भिन्ना यल्लोके निजकर्मभिः परितुष्येत्ततस्तात तावन्मात्रेण पूरुषः दैवोपसादितं यावद्वीक्ष्येश्वरगतिं बुधः अथ मात्रोपदिष्टेन योगेनावरुरुत्ससि यत् प्रसादं स वै पुंसां दुराराध्यो मतो मम मुनयः पदवीं यस्य निःसङ्गेनोरुजन्मभिः न विदुर्मृगयन्तोऽपि तीव्रयोगसमाधिना अतो निवर्ततामेष निर्बन्धस्तव निष्फलः यतिष्यति भवान् काले श्रेयसां समुपस्थिते यस्य यद्दैव विहितं शतेन सुखदुःखयोः आत्मानं तोषयन् देहि तमसः पारमृच्छति गुणाधिकान् मुदं लिप्सेदनुक्रोशं गुणाधमात् मैत्रीं समानादनविच्छेन्न तापैरभिभूयते ध्रुव उवाच
सोऽयं शमो भगवता सुखदुःखहतात्मनां दर्शितः कृपया पुंसां दुर्दर्शोऽस्मद्विधैस्तु यः अथापि मे विनीतस्य क्षात्रं घोरमुपेयुषः सुरुच्या दुर्वचो बाणैर्न भिन्ने श्रयते हृदि पदं त्रिभुवनोत्कृष्टं जिगीषोः साधुवर्त्म मे ब्रूह्यश्मत्पितृभिर्ब्रह्मन् नन्यैरप्यनधिष्ठितं नूनं भवान् भगवतो योऽङ्गजः परमेष्ठिनः वितुदन्नटते वीणां हितार्थं जगतोऽर्कवत्। मैत्रेय उवाच इत्योदाहृतमाकर्ण्य भगवान् नारदस्तदा प्रीतः प्रत्याह तं बालं सद्वाक्यमनुकम्पया। नारद उवाच जनन्याभिहितः पन्थाः शवै निःश्रेयसस्यते भगवान् वासुदेवस्तं भज तत्प्रवणात्मना धर्मार्थकाममोक्षाख्यं य इच्छेत् श्रेय आत्मनः एकमेव हरेस्तत्र कारणं पादसेवनं तत्तात् गच्छ भद्रं ते यमुनायास्तटं शुचि पुण्यं मधुवनं यत्र सान्निध्यं नित्यदा हरेः स्नात्वानुशवनं तस्मिन् कालिन्द्याः सलिले शिवे कृत्वोचितानि निवसन् नात्मनः कल्पितासनः प्राणायामेन त्रिवृता प्राणेन्द्रियमनोमलं शनैर्व्युदस्याभिध्यायेन् मनसा गुरुणा गुरुं प्रसादाभिमुखं शश्वत् प्रसन्नवदने क्षणं सुनासं शुभ्रुवं चारु कपोलं सुरसुन्दरं तरुणं रमणीयाङ्ग मरुणोष्ठे क्षणाधरम् प्रणताश्रयणं नृम्णं शरण्यं करुणार्णवं श्रीवत्साङ्कं घनश्यामं पुरुषं वनमालिनं शङ्खचक्रगदापद्मैरभिव्यक्तचतुर्भुजं किरीटिनं कुण्डलिनं केयूरवलयान्वितं कौस्तुभाभरणग्रीवं पीतकौशेयवाससं काञ्चीकलापपर्यस्तं लसत्काञ्चननूपुरं दर्शनीयतमं शान्तं मनोनयनवर्धनं पद्भ्यां नखमणिश्रेण्यां विलसद्भ्यां समर्चताम् हृतपद्मकर्णिकाधिष्ण्य माक्रम्यात्मन्यवस्थितं स्मयमानमभिध्यायेत् सानुरागावलोकनं नियतेनैकभूतेन मनसा वरदर्शभम् एवं भगवतो रूपं सुभद्रं ध्यायतो मनः निर्वृत्या परया तूर्णं सम्पन्नं न निवर्तते जप्यश्च परमो गुह्यः
श्रूयतां मे नृपात्मज। यं सप्तरात्रं प्रपठन् पुमान् पश्यति खेचरान्। ॐ नमो भगवते वासुदेवाय। मन्त्रेणानेन देवस्य कुर्याद् द्रव्यमयं बुधः। सपर्यां विविधैर्द्रव्यैर्देशकालविभागवित्। सलिलैः शुचिभिर्माल्यैर्वन्यैर्मूलफलादिभिः। शस्ताङ्कुरांशुकैश्चार्चेत् तुलस्या प्रियया प्रभुम्। लब्ध्वा द्रव्यमयीमर्चां क्षेत्यं वा दिशु वार्चयेत्। आभृतात्मा मुनिः शान्तो यतवाङ्मितवन्यभुक्। स्वेच्छावतारचरितै रचिन्त्य निजमायया। करिष्यत्युत्तमश्लोकस्तद्ध्यायेदहृदयङ्गमम्। परिचर्या भगवतो यावत्यः पूर्वसेविताः। ता मन्त्रहृदयेनैव प्रयुञ्ज्यान्मन्त्रमूर्तये। एवं कायेन मनसा वचसा च मनोगतं। परिचर्यमाणो भगवान् भक्तिमतपरिचर्यया। पुंसाममायिनां सम्यग् भजतां भाववर्धनः। श्रेयोद्दिशत्यभिमतं यद्धर्मादिषु देहिनां। विरक्तश्चेन्द्रियरतौ भक्तियोगेन भूयसा। तं निरन्तरभावेन भजेताद्धा विमुक्तये। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः। ययौ मधुवनं पुण्यं हरेश्चरणचर्चितं। तपोवनं गते तस्मिन् प्रविष्टोऽन्तःपुरं मुनिः। अर्हितार्हणको राज्ञा सुखासेन उवाच तम्। नारद उवाच राजन् किं ध्यायसे दीर्घं मुखेन परिशुष्यता। किं वा नरिष्यते कामो धर्मो वार्थेन संयुतः। राजोवाच श्रुतो मे बालको ब्रह्मन् स्त्रीणेनाकरुणात्मना। निर्वासितः 5 वर्षः सह मात्रा महान् कविः। अप्यनाथं वने ब्रह्मन् मास्मादन्त्यर्भकं वृकाः। श्रान्तं शयानं क्षुधितं परिम्लानमुखाम्बुजम्। अहो मे बत दौरात्म्यं स्त्रीजितस्योपधारय। योऽङ्कं प्रेम्णारुरुक्षन्तं नाभ्यनन्दमसत्तमः। नारद उवाच मामाशुचः स्वतनयं देवगुप्तं विशाम्पते। तत्प्रभावमविज्ञाय प्रावृङ्क्ते यद्यशो जगत्। सुदुष्करं कर्म कृत्वा लोकपालैरपि प्रभुः। एष्यत्यचिरतो राजन् यशो विपुलयस्तव। मैत्रेय उवाच इति देवर्षिणा प्रोक्तं विश्रुत्य जगतीपतिः। राजलक्ष्मीमनादृत्य पुत्रमेवान्वचिन्तयत्। तत्राभिषिक्तः प्रयतस्तामुपोष्य विभावरीं।
समाहितः पर्यचरद् ऋष्यादेशेन पूरुषम् त्रिरात्रान्ते कपित्थबदराशनः आत्मवृत्त्यनुसारेण माशं निन्येर्चयन् हरिम् द्वितीयं च तथा माशं षष्ठेर्भको दिने तृणपर्णादिभिः शीर्णैः कृतान्नोऽभ्यर्चयद् विभुम् तृतीयं चानयन्माशं नवमे हनि अभक्ष उत्तमश्लोकमुपाधावत समाधिना चतुर्थमपि वै माशं द्वादशे हनि वायुभक्षो जितश्वासो ध्यायन् देवमधारयत् पञ्चमे मास्यनुप्राप्ते जितश्वासो नृपात्मजः ध्यायन् ब्रह्मपदैकेन तस्थौ स्थाणुरिवाचलः सर्वतो मन आकृष्य हृदि भूतेन्द्रियाशयम् ध्यायन् भगवतो रूपं नाद्राक्षीत किञ्चनापरम् आधारं महदादीनां प्रधानपुरुषेश्वरम् ब्रह्मधारयमाणस्य त्रयो लोकाश्च कम्पिरे यदैकपादेन शपार्थिवार्भकस्तस्थौ तदङ्गुष्ठनिपीडिता मही ननाम तत्रार्धनिभेन्द्रधिष्ठिता तरीव शव्यै तरतः पदे पदे तस्मिन्नभिध्यायति विश्वमात्मनो द्वारं निरुध्याशुमनन्यया धिया लोकानिरुच्छ्वासनिपीडिताभृशं शलोकपालाः शरणं ययुर्हरिं देवाऊचुः नैवं विदामो भगवन् प्राणरोधं चराचरस्याखिलसत्त्वधाम्नः विधेहि तन्नो वृजिनादविमोक्षं प्राप्ता वयं त्वां शरणं शरण्यम् श्रीभगवानुवाच मा भैष्टबालं तपसो दुरत्ययान् निवर्तयिष्ये प्रतियात स्वधाम यतो हि वः प्राणनिरोध आशी दौत्तानपादिर्मयि संगतात्मा। जय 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 श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थे स्कन्धे अष्टमः श्रीनारायणार्पणमस्तु।